गजेन्द्र मोक्ष श्री शुक उवाच एवं व्यवसितो बोध्या समाधाय मनोहृदे जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितं श्री गजेन्द्र उवाच ओम नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादि बीजाय परेशाया विधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्मात् परस्तं प्रपद्ये स्वयंभुवं स्यः स्वात्मनिदं निजमार्ययार्पितं क्वचिद्विभातं क्वच तत्तिरोहितम् अविद्यदृक्साक्षभुयं तदीक्षते स आत्ममूलो वतमात्परात्परः कालेन पञ्चत्वमितेषु कृत्नसो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासिदगहनं गभीरं यस्तस्य पारे विभिराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुं यथा नटश्चाकृतिभिर्विचेष्टतो दूरत्ययानुक्रमणः समावतु दिग्दृक्षयो यश्च पदं सुमङ्गलं विमुक्तसङ्गामुनयः सुसाधवः चरन्त्यलोकव्रतमं व्रणं वने भूतात्मभूता सुहृदः समे गतिः न विद्यते यश्च न जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छते तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गीरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तोभ्यं सर्वाधक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभाषाय ते नमः नमो नमस्ते खिलकारणाय निष्कारणाय भूतकारणाय सर्वागमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणारिच्छन्न चतुष्णपाय तच्छोभ विस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्न पशुपाश विमोक्षणाय मुक्ताय भूरि करुणाय नमो लयाय स्वांशेन सर्वतनुभृन्न मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु शक्तेर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिस्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टा गतिमाप्नुवन्ते किं त्वाशिशोरात्यपि देहमव्ययम् करोतु मेदभ्रदयो विमोक्षणम् एकान्तिनोतश्च न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमच्छरं ब्रह्म परम्परेश मव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूर मनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन हल्व्या च कलया कृतः यथार्चिशोग्रे सवितुर्गभस्तयो
निर्यान्ति संज्ञात् सकृत् सरोषिषः तथा यतो यम गुण संप्रभाहो बुद्धिर्मनः खानि शरीर सर्गः स वै न देवासुरमर्त्यतिर्यं न स्त्री न षण्डो न पुमान जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयता स देशः जिजीविषे नाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्याः इच्छामि कालेन यस्य विप्लव तस्यात्मलोकावरणश्च मोक्षम् सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मा मनजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनोऽयं प्रपश्यन्ति योगेशं तं नमोऽस्म्यहम् नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदित्रियाणामनवाप्नवर्तने नायं वेदसमात्मानं यक्षत्याहं धियाहतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम् हरे राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे हरे एवं व्यवसितो बोध्या समाधाय मनोहृदे जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितं श्रीगजेन्द्र उवाच ओं नमो भगवते तस्मै यत्एजच्चिदात्मकम् पुरुषायादिबीजाय परेशाया विधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्मात् परस्तं प्रपद्ये स्वयंभुवं स्यः स्वात्मनिदं निजमार्ययार्पितं क्वचिद्विभातं क्वच तत्तिरोहितम् अविद्यदृक्साच्छभुयं तदीक्षते स आत्ममूलो वतमात्परात्परः कालेन पञ्चत्वमितेषु कृत्नसो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासिदगहनं गभीरं यस्तस्य पारे विविराजते विभुः न यस्य देवारिषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुं यथा नटश्चाकृतिभिर्विचेष्टतो दूरत्ययानुक्रमणः समावतु दिग्दृक्षयो यश्च पदं सुमङ्गलं विमुक्तसङ्गामुनयः सुसाधवः चरन्त्यलोकव्रतमं व्रणं वने भूतात्मभूता सुहृदः समे गतिः न विद्यते यश्च न जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छते तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गीरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तोभ्यं सर्वाधक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभाषाय ते नमः नमो नमस्ते खिलकारणाय निष्कारणाय भूतकारणाय सर्वागमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणारिच्छन्न च दुष्णपाय तच्छोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्न पशुपाशविमोक्षणाय मुक्ताय भूरिकरुणाय नमो लयाय
स्वांशेन सर्वतनुभृन्न मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते। आत्मात्मजाप्त गृह वित्त जनेषु शक्तेर दुष्प्रापणाय गुणसंग विवर्जिताय मुक्तात्मभिस्र हृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय। यं धर्म कामार्थ विमुक्ति कामा भजन्त इष्टा गतिमाप्नुवन्ते किं त्वाशिषो रात्यपि देहमव्ययम् करोतु मे दभ्रदयो विमोक्षणम्। एकान्तिनो तस्य न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः। अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः। तमच्छरं ब्रह्म परम्परेश मव्यक्तमाध्यात्मिकयोगगम्यम्। अतीन्द्रियं सूक्ष्ममिवातिदूर मनन्तमाद्यं परिपूर्णमीडे। यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन हल्व्या च कलया कृतः। यथार्चिशोग्रे सवितुर्गभस्तयो निर्यान्ति संयात्सकृत्सरोषिषः। तथा यतो यं गुणसंप्रभावो बुद्धिर्मनः खानि शरीरसर्गः। स वै न देवासुरमर्चतिर्यं न स्त्री न षण्डो न पुमान जन्तुः। नायं गुणः कर्म न सन् न चासन् निषेधशेषो जयता स देशः। जिजीविषे नाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्याः। इच्छामि कालेन यस्य विप्लव तस्यात्मलोकावरणस्य मोक्षम्। सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मा मनजं ब्रह्म प्रणतोऽस्मि परं पदम्। योगरन्धितकर्माणो हृदि योगविभाविते योगिनोऽयं प्रपश्यन्ति योगेशं तं नमोऽस्म्यहम्। नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदित्रियाणामनवाप्नवर्तने। नायं वेदसमात्मानं यक्षत्याहं धियाहतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम्। हरे राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे हरे। एवं व्यवसितो बोध्या समाधाय मनो हृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितं। श्री गजेन्द्र उवाच। ओं नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादि बीजाय परेशाया विधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्मात् परस्तं प्रपद्ये स्वयंभुवं। स्यः स्वात्मनिदं निजमार्ययार्पितं क्वचिद्विभातं क्वच तत्तिरोहितम्। अविद्यदृक्साच्छभुयं तदीक्षते स आत्ममूलो वतमात्परात्परः। कालेन पञ्चत्वमितेषु कृत्नसु लोकेषु पालेषु च सर्वहेतुषु। तमस्तदासिदगहनं गभीरं यस्तस्य पारे विभिराजते विभुः। न यस्य देवारिषयः पदं विदुर् जन्तुः पुनः कोऽर्हति गन्तुमीरितुं। यथा नटश्चाकृतिभिर्विचेष्टतो दूरत्ययानुक्रमणः समावतु। दिग्दृक्षयो यश्च पदं सुमङ्गलं विमुक्तसङ्गामुनयः सुसाधवः। चरन्त्यलोकव्रतमं व्रणं वने भूतात्मभूता सुहृदः समे गतिः। न विद्यते यश्च न जन्म कर्म वा न नामरूपे गुणदोष एव वा। तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छते तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये। अरूपायोरुरूपाय नम आश्चर्यकर्मणे। नम आत्मप्रदीपाय साक्षिणे परमात्मने।
नमो गीरां विदुराय मनसश्चेतसामपि सत्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाण सुखसंविदे नमः शांताय घोराय मूढ़ाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तोभ्यं सर्वाधक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभाषाय ते नमः नमो नमस्ते खिलकारणाय निष्कारणाय भूतकारणाय सर्वागमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणारिच्छन्न चतुष्णपाय तच्छोभ विस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि माद्रिक प्रपन्न पशुपाश विमोक्षणाय मुक्ताय भूरि करुणाय नमो लयाय स्वांशेन सर्वतनुभृन्न मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्त गृहवित्त जनेषु शक्तेर् दुष्प्रापणाय गुणसंग विवर्जिताय मुक्तात्मभिस्रहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्म कामार्थ विमुक्ति कामा भजन्त इष्टा गतिमाप्नुवन्ते किं त्वाशिशोरात्यपि देहमव्ययम् करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो तश्च न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमच्छरं ब्रह्म परम्परेश मव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूर मनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन हल्व्या च कलया कृतः यथार्चिशोग्रे सवितुर्गभस्तयो निर्यान्ति संयाचकृत्सरोषिषः तथा यतो यं गुणसंप्रभावो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्त्यतिर्यं न स्त्री न षण्डो न पुमान जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयता स देशः जिजीविषे नाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्याः इच्छामि कालेन्न यस्य विप्लव तस्यात्मलोकावरणश्च मोक्षम् सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मा मनजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनोऽयं प्रपश्यन्ति योगे शन्तं नमोऽस्म्यहम् नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदित्रियाणामनवाप्नवर्तने नायं वेदसमात्मानं यक्षत्याहं धियाहतं तन्दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम् हरे राम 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 हरे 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 कृष्ण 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 हरे हरे एवं व्यवसितो बोध्या समाधाय मनोहृदे जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितं श्रीगजेन्द्र उवाच ओं नमो भगवते तस्मै यत्एतच्चिदात्मकं पुरुषायादिबीजाय परेशाया विधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्मात् परस्तं प्रपद्ये स्वयंभुवं स्यः स्वात्मनिदं निजमार्ययार्पितं क्वचिद्विभातं क्वच तत्तिरोहितं
अविद्यदृक्षा छभुयं तदीक्षते स आत्ममूलो वतमात्परात्परः कालेन पञ्चत्वमितेषु कृत्नसो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासिदगहनं गभीरं यस्तस्य पारे विभिराजते विभुः न यस्य देवा ऋषयः पदं विदुर् जन्तुः पुनः कोऽर्हति गन्तुमीरितुं यथा नटश्चाकृतिभिर्विचेष्टतो दूरत्ययानुक्रमणः समावतु दिग्दृक्षयो यश्च पदं सुमङ्गलं विमुक्तसङ्गामुनयः सुसाधवः चरन्त्यलोकव्रतमं व्रणं वने भूतात्मभूता सुहृदः समे गतिः न विद्यते यश्च न जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छते तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गीरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तोभ्यं सर्वाधक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभाषाय ते नमः नमो नमस्ते खिलकारणाय निष्कारणाय भूतकारणाय सर्वागमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणारिच्छन्न चतुष्णपाय तच्छोभ विस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्न पशुपाश विमोक्षणाय मुक्ताय भूरि करुणाय नमो लयाय स्वांशेन सर्वतनुभृन्न मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु शक्तेर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिस्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टागतिमाप्नुवन्ते किं त्वाशिशोरात्यपि देहमव्ययम् करोतु मेदभ्रदयो विमोक्षणम् एकान्तिनो तस्य न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमच्छरं ब्रह्म परम्परेश मव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूर मनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन हल्व्या च कलया कृतः यथार्चिशोग्रे सवितुर्गभस्तयो निर्यान्ति संयात्सकृत्सरोषिषः तथा यतो यं गुणसम्प्रभाहो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्चतिर्यं न स्त्री न षण्डो न पुमान जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयता स देशः जिजीविषे नाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्याः इच्छामि कालेन्न यस्य विप्लव तस्यात्मलोकावरणश्च मोक्षम् सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मा मनजं ब्रह्म प्रणतोऽस्मि परं पदम्
योगरंधित कर्माणो हृदि योग विभाविते योगिनोयं प्रपश्यन्ति योगे शम्तं नमोऽस्म्यहम्। नमो नमस्तुभ्यं सह्यवेग शक्तित्रयाय अखिलधिगुणाय प्रपन्नपालाय दुरंतशक्तये कदित्रियाणां मनवाप्नवर्तने नायं वेदसमात्मानं यक्षत्याहं धियाहतं तंदुरत्यय माहात्म्यं भगवन्तमितोऽस्म्यहम्। हरे राम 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 हरे हरे, हरे कृष्णा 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 हरे हरे। एवं व्यवसितो बोध्या समाधाय मनोहृदे जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितं। श्री गजेन्द्र उवाच ओम नमो भगवते तस्मै यत्एजच्चिदात्मकम् पुरुषायादिबीजाय परेशाय विधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्मात् परस्तं प्रपद्ये स्वयंभुवं यः स्वात्मनिदं निजमार्ययार्पितं क्वचिद्विभातं क्वच तत्तिरोहितम् अविद्यदृक्साक्षभुयं तदीक्षते स आत्ममूलो वतमात्परात्परः। कालेन पञ्चत्वमितेषु कृत्नसो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासिदगहनं गभीरं यस्तस्य पारे विविराजते विभुः। न यस्य देवारिषयः पदं विदुर् जन्तुः पुनः कोऽर्हति गन्तुमीरितुम् यथा नटश्चाकृतिभिर्विचेष्टतो दूरत्ययानुक्रमणः समावतु। दिग्दृक्षयो यश्च पदं सुमङ्गलं विमुक्तसङ्गामुनयः सुसाधवः चरन्त्यलोकव्रतमं व्रणं वने भूतात्मभूता सुहृदः समे गतिः। न विद्यते यश्च न जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसंभवाय यः स्वमायया तान्यनुकालमृच्छते तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गीरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तोभ्यं सर्वाधक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः। सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभाषाय ते नमः। नमो नमस्ते खिलकारणाय निष्कारणाय भूतकारणाय सर्वागमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणारिच्छन्न च दुष्णपाय तच्छोभ विस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि। मादृक्प्रपन्न पशुपाश विमोक्षणाय मुक्ताय भूरि करुणाय नमोलयाय स्वांशेन सर्वतनुभृन्न मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते। आत्मात्मजाप्तगृहवित्तजनेषु शक्तेर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिस्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय। यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टागतिमाप्नुवन्ते किं त्वाशिशोरात्यपि देहमव्ययम् करोतु मे दभ्रदयो विमोक्षणम्। एकान्तिनोतश्च न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं
गायन्त आनंद समुद्रमग्नः तमच्छरं ब्रह्म परम्परेश मव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवाति दूर मनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन हल्व्या च कलया कृतः यथार्चिशोग्रे सवितुर्गभस्तयो निर्यान्ति संयाचकृत्सरोषिषः तथा यतो यम गुणसंप्रभावो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्चतिर्यं न स्त्री न षण्डो न पुमान जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयता स देशः जिजीविषे नाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्याः इच्छामि कालेन यस्य विप्लव तस्यात्मलोकावरणश्च मोक्षम् सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मा मनजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनोऽयं प्रपश्यन्ति योगेशं तं नमोऽस्म्यहम् नमो नमस्तुभ्यमसह्यवेग शक्तित्रयाय अखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदित्रियाणामनवाप्नवर्तने नायं वेदसमात्मानं यक्षत्याहं धियाहतं तन्दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम् हरे राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे हरे एवं व्यवसितो बोध्या समाधाय मनो हृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितं श्री गजेन्द्र उवाच ओं नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादि बीजाय परेशाया विधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्मात् परस्तं प्रपद्ये स्वयंभुवं स्यः स्वात्मनिदं निजमार्ययार्पितं क्वचिद्विभातं क्वच तत्तिरोहितम् अविद्यदृक्साच्छभुयं तदीक्षते स आत्ममूलोऽवतमात्परात्परः कालेन पञ्चत्वमितेषु कृत्नसु लोकेषु पालेषु च सर्वहेतुषु तमस्तदासिदगहनं गभीरं यस्तस्य पारे विभिराजते विभुः न यस्य देवारिषयः पदं विदुर् जन्तुः पुनः कोऽर्हति गन्तुमीरितुं यथा नटश्चाकृतिभिर्विचेष्टतो दूरत्ययानुक्रमणः समावतु दिग्दृक्षयो यश्च पदं सुमङ्गलं विमुक्तसङ्गामुनयः सुसाधवः चरन्त्यलोकव्रतमं व्रणं वने भूतात्मभूता सुहृदः समे गतिः न विद्यते यश्च न जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छते तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गीरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तोभ्यं सर्वाधक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदा भाषाय ते नमः नमो नमस्तेऽखिलकारणाय
निष्कारणाय हितकारणाय सर्वागमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणारिच्छन्न चतुष्णपाय तच्छोभ विस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि माद्रिक प्रपन्न पशुपाश विमोक्षणाय मुक्ताय भूरि करुणाय नमोलयाय स्वांशेन सर्वतनुभृन्न मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्त गृह वित्त जनेषु शक्तेर दुष्प्रापणाय गुणसंग विवर्जिताय मुक्तात्मभिस्रहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्म कामार्थ विमुक्ति कामा भजन्त इष्टा गतिमाप्नुवन्ते किं त्वाशिषो रात्यपि देहमव्ययम् करोतु मेदभ्रदयो विमोक्षणम् एकान्तिनो तस्य न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमच्छरं ब्रह्म परं परेश मव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूर मनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन हल्व्या च कलया कृतः यथार्चिशोग्रे सवितुर्गभस्तयो निर्यान्ति संयाचकृत्सरोषिषः तथा यतो यं गुणसंप्रभावो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्त्यतिर्यं न स्त्री न षण्डो न पुमान जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयता स देशः जिजीविषे नाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्याः इच्छामि कालेन्न यस्य विप्लव तस्यात्मलोकावरणश्च मोक्षम् सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मा मनजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनोऽयं प्रपश्यन्ति योगेशं तं नमोऽस्म्यहं नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदित्रियाणामनवाप्नवर्तने नायं वेदसमात्मानं यक्षत्याहं धियाहतं तन्दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहं हरे राम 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 हरे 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 कृष्ण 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 हरे हरे एवं व्यवसितो बोध्या समाधाय मनो हृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितं श्रीगजेन्द्र उवाच ओं नमो भगवते तस्मै यत्एतच्चिदात्मकं पुरुषायादिबीजाय परेशाया विधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्मात् परस्तं प्रपद्ये स्वयंभुवं स्यः स्वात्मनिदं निजमार्ययार्पितं क्वचिद्विभातं क्वच तत्तिरोहितम् अविद्यदृक्साक्षभुयं तदीक्षते स आत्ममूलो वतमात्परात्परः कालेन पञ्चत्वमितेषु कृत्नसो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासिदगहनं गभीरं यस्तस्य पारे विभिराजते विभुः न यस्य देवा ऋषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुं यथा नटश्चाकृतिभिर्विचेष्टतो दूरत्ययानुक्रमणः समावतु दिग्दृक्षयो यश्च पदं सुमङ्गलं विमुक्तसङ्गामुनयः सुसाधवः चरन्त्यलोकव्रतमं व्रणं वने
भूतात्म भूता सुहृदः समे गतिः न विद्यते यश्च न जन्म कर्म वा न नाम रूपे गुणदोष एव वा तथापि लोकाप्यय संभवाय यः स्वमायया तान्यनुकालमृच्छते तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गीरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तोभ्यं सर्वाधक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभाषाय ते नमः नमो नमस्ते खिलकारणाय निष्कारणाय भूतकारणाय सर्वागमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणारिच्छन्न चतुष्णपाय तच्छोभ विस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्न पशुपाश विमोक्षणाय मुक्ताय भूरि करुणाय नमो लयाय स्वांशेन सर्वतनुभृन्न मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्त गृहवीत्त जनेषु शक्तेर् दुष्प्रापणाय गुणसंग विवर्जिताय मुक्तात्मभिस्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थ विमुक्तिकामा भजन्त इष्टा गतिमाप्नुवन्ते किं त्वाशिशोरात्यपि देहमव्ययम् करोतु मेदभ्रदयो विमोक्षणम् एकान्तिनो तस्य न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमच्छरं ब्रह्म परम्परेश मव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूर मनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन हल्व्या च कलया कृतः यथार्चिशोग्रे सवितुर्गभस्तयो निर्यान्ति संयात्सकृत्सरोषिषः तथा यतोऽयं गुणसंप्रभावो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्त्यतिर्यं न स्त्री न षण्डो न पुमान जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयता स देशः जिजीविषे नाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्याः इच्छामि कालेन यस्य विप्लव तस्यात्मलोकावरणश्च मोक्षम् सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मा मनजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनोऽयं प्रपश्यन्ति योगेशं तं नमोऽस्म्यहम् नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदित्रियाणामनवाप्नवर्तने नायं वेदसमात्मानं यक्षत्याहं धियाहतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम् हरे राम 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 हरे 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 कृष्ण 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 हरे हरे एवं व्यवसितो बोध्या समाधाय मनोहृदे
जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितं। श्री गजेन्द्र उवाच, ओम नमो भगवते तस्मै यत्एतच्चिदात्मकम् पुरुषायादिबीजाय परेशाया विधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योस्मात् परस्मात् परस्तं प्रपद्ये स्वयंभुवं यः स्वात्मनिदं निजमार्ययार्पितं क्वचिद्विभातं क्वच तत्तिरोहितम् अविद्यदृक्साच्छभुयं तदीक्षते स आत्ममूलो वतमात्परात्परः कालेन पञ्चत्वमितेषु कृत्नसो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासिदगहनं गभीरं यस्तस्य पारे विविराजते विभुः न यस्य देवारिषयः पदं विदुर् जन्तुः पुनः कोऽर्हति गन्तुमीरितुं यथा नटश्चाकृतिभिर्विचेष्टतो दूरत्ययानुक्रमणः समावतु दिग्दृक्षयो यश्च पदं सुमङ्गलं विमुक्तसङ्गामुनयः सुसाधवः चरन्त्यलोकव्रतमं व्रणं वने भूतात्मभूता सुहृदः समे गतिः न विद्यते यश्च न जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसंभवाय यः स्वमायया तान्यनुकालमृच्छते तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गीरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तोभ्यं सर्वाधक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभाषाय ते नमः नमो नमस्ते खिलकारणाय निष्कारणाय भूतकारणाय सर्वागमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणारिच्छन्न च दुष्णपाय तच्छोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्न पशुपाशविमोक्षणाय मुक्ताय भूरिकरुणाय नमोलयाय स्वांशेन सर्वतनुभृन्न मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु शक्तेर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिस्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टागतिमाप्नुवन्ते किं त्वाशिशोरात्यपि देहमव्ययम् करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनोतश्च न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमच्छरं ब्रह्म परं परेश मव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूर मनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन हल्व्या च कलया कृतः यथार्चिशोग्रे सवितुर्गभस्तयो निर्यान्ति संयात्सकृत्सरोषिषः तथा यतोऽयं गुणसम्प्रभावो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्त्यतिर्यङ्
न स्त्री न षण्डो न पुमान जन्तुः नायं गुणः कर्म न सन् न चासन् निषेधशेषो जयता स देशः जिजीविषे नाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्याः इच्छामि कालेन यस्य विप्लव तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मा मनजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनोऽयं प्रपश्यन्ति योगेशं तं नमोऽस्म्यहम् नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदित्रियाणामनवाप्नवर्तने नायं वेदसमात्मानं यक्षत्याहं धियाहतं तन्दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम् हरे राम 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 हरे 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 कृष्ण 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 हरे हरे एवं व्यवसितो बोध्या समाधाय मनो हृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितं श्री गजेन्द्र उवाच ओं नमो भगवते तस्मै यत् एतच्चिदात्मकं पुरुषायादि बीजाय परेशाया विधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्मात् परस्तं प्रपद्ये स्वयंभुवम् स्यः स्वात्मनिदं निजमार्ययार्पितं क्वचिद्विभातं क्वच तत्तिरोहितम् अविद्यदृक्साच्छभुयं तदीक्षते स आत्ममूलो वतमात्परात्परः कालेन पञ्चत्वमितेषु कृत्नसो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासिदगहनं गभीरं यस्तस्य पारे विभिराजते विभुः न यस्य देवारिषयः पदं विदुर्जन्तुः पुनः कोऽर्हति गन्तुमीरितुं यथा नटश्चाकृतिभिर्विचेष्टतो दूरत्ययानुक्रमणः समावतु दिग्दृक्षयो यश्च पदं सुमङ्गलं विमुक्तसङ्गामुनयः सुसाधवः चरन्त्यलोकव्रतमं व्रणं वने भूतात्मभूता सुहृदः समे गतिः न विद्यते यश्च न जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छते तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गीरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तोभ्यं सर्वाधक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदा भाषाय ते नमः नमो नमस्ते खिलकारणाय निष्कारणाय भूतकारणाय सर्वागमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणारिच्छन्न च दुष्णपाय तच्छोभ विस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्न पशुपाशविमोक्षणाय मुक्ताय भूरि करुणाय नमो लयाय स्वांशेन सर्वतनुभृन्न मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु शक्तेर् दुष्प्रापणाय गुणसङ्गविवर्जिताय
मुक्तात्मभिस्त्र हृदये परिभाविताय ज्ञानात्मने भगवते नमः ईश्वराय। यं धर्म कामार्थ विमुक्ति कामा भजन्त इष्टा गतिमाप्नुवन्ते। किं त्वाशिषो रात्यपि देहमव्ययम् करोतु मेदभ्रदयो विमोक्षणम्। एकान्तिनो तश्चन कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः। अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः। तमच्छरं ब्रह्म परम्परेश मव्यक्तमाध्यात्मिकयोगगम्यम्। अतीन्द्रियं सूक्ष्ममिवातिदूर मनन्तमाद्यं परिपूर्णमीडे। यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन हल्व्या च कलया कृतः। यथार्चिशोग्रे सवितुर्गभस्तयो निर्यान्ति संयाचकृत्सरोषिषः। तथा यतो यं गुणसंप्रभावो बुद्धिर्मनः खानि शरीरसर्गः। स वै न देवासुरमर्त्यतिर्यं न स्त्री न षण्डो न पुमान जन्तुः। नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयता स देशः। जिजीविषे नाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्याः। इच्छामि कालेन्न यस्य विप्लव तस्यात्मलोकावरणस्य मोक्षम्। सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मा मनजं ब्रह्म प्रणतोऽस्मि परं पदम्। योगरन्धितकर्माणो हृदि योगविभाविते योगिनोऽयं प्रपश्यन्ति योगेशं तं नमोऽस्म्यहम्। नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदित्रियाणामनवाप्नवर्तने। नायं वेदसमात्मानं यक्षत्याहं धियाहतं तन्दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम्। हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे। एवं व्यवसितो बोध्या समाधाय मनो हृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितम्। श्रीगजेन्द्र उवाच। ओं नमो भगवते तस्मै यत्एतच्चिदात्मकम् पुरुषायादिबीजाय परेशाया विधीमहि। यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्मात् परस्तं प्रपद्ये स्वयंभुवं। स्यः स्वात्मनिदं निजमार्ययार्पितं क्वचिद्विभातं क्वच तत्तिरोहितम्। अविद्यदृक्साक्षभुयं तदीक्षते स आत्ममूलो वतमात्परात्परः। कालेन पञ्चत्वमितेषु कृत्नसु लोकेषु पालेषु च सर्वहेतुषु। तमस्तदासिदगहनं गभीरं यस्तस्य पारे विभिराजते विभुः। न यस्य देवा ऋषयः पदं विदुर् जन्तुः पुनः कोऽर्हति गन्तुमीरितुम्। यथा नटश्चाकृतिभिर्विचेष्टतो दूरत्ययानुक्रमणः समावतु। दिग्दृक्षयो यश्च पदं सुमङ्गलं विमुक्तसङ्गामुनयः सुसाधवः। चरन्त्यलोकव्रतमं व्रणं वने भूतात्मभूता सुहृदः समे गतिः। न विद्यते यश्च न जन्म कर्म वा न नामरूपे गुणदोष एव वा। तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छते तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये। अरूपायोरुरूपाय नम आश्चर्यकर्मणे। नम आत्मप्रदीपाय साक्षिणे परमात्मने। नमो गीरां विदूराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता। नमः कैवल्यनाथाय निर्वाणसुखसंविदे।
नमः शांताय घोराय मूढ़ाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञान घनाय च क्षेत्रज्ञाय नमस्तोभ्यं सर्वाधक्षाय साक्षिणे पुरुषायात्ममूलाय मूल प्रकृतये नमः सर्वेन्द्रिय गुणद्रष्टे सर्व प्रत्यय हेतवे असताक्षाय योक्ताय सदा भाषाय ते नमः नमो नमस्ते खिल कारणाय निष्कारणाय भूतकारणाय सर्वागमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणारिच्छन्न चतुष्णपाय तच्छोभ विस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि माद्रिक प्रपन्न पशुपाश विमोक्षणाय मुक्ताय भूरि करुणाय नमो लयाय स्वांशेन सर्वतनुभृन्न मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्त गृहवित्त जनेषु शक्तेर् दुष्प्रापणाय गुणसंग विवर्जिताय मुक्तात्मभिस्र हृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्म कामार्थ विमुक्ति कामा भजन्त इष्टा गतिमाप्नुवन्ते किं त्वाशिशोरात्यपि देहमव्ययम् करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनो तस्य न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमच्छरं ब्रह्म परम्परेश मव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूर मनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन हल्व्या च कलया कृतः यथार्चिशोग्रे सवितुर्गभस्तयो निर्यान्ति संयात्सकृत्सरोषिषः तथा यतो यं गुणसंप्रभाहो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्त्यतिर्यं न स्त्री न षण्डो न पुमान जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयता स देशः जिजीविषे नाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्याः इच्छामि कालेन यस्य विप्लव तस्यात्मलोकावरणश्च मोक्षम् सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मा मनजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनोऽयं प्रपश्यन्ति योगेशं तं नमोऽस्म्यहम् नमो नमस्तुभ्यमसह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदित्रियाणामनवाप्नवर्तने नायं वेदसमात्मानं यक्षत्याहं धियाहतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम् हरे राम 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 हरे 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 कृष्ण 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 हरे हरे एवं व्यवसितो बोध्या समाधाय मनोहृदे जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितं श्रीगजेन्द्र उवाच ओं नमो भगवते तस्मै यत् एजच्चिदात्मकं पुरुषायादिबीजाय परेशाया विधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्मात् परस्तं प्रपद्ये स्वयंभुवम् यः स्वात्मनिदं निजमार्ययार्पितं क्वचिद्विभातं क्वच तत्तिरोहितम् अविद्यदृक्साच्छभुयं तदीक्षते स आत्ममूलो वतमात्परात्परः कालेन पञ्चत्वमितेषु कृत्नसो लोकेषु पालेषु च सर्वहेतुषु
तमस्तदासीद गहनं गभीरं यस्तस्य पारे विविराजते विभुः न यस्य देवा ऋषयः पदं विदुर् जन्तुः पुनः कोऽर्हति गन्तुमीरितुं यथा नटश्चाकृतिभिर्विचेष्टतो दूरत्ययानुक्रमणः समावतु दिग्दृक्षयो यश्च पदं सुमङ्गलं विमुक्तसङ्गामुनयः सुसाधवः चरन्त्यलोकव्रतमं व्रणं वने भूतात्मभूता सुहृदः समे गतिः न विद्यते यश्च न जन्म कर्म वा न नामरूपे गुणदोष एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छते तस्मै नमः परेशाय ब्रह्मणे नन्यशक्तये अरूपायोरुरूपाय नम आश्चर्यकर्मणे नम आत्मप्रदीपाय साक्षिणे परमात्मने नमो गीरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्म्येण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तोभ्यं सर्वाधक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असताक्षाय योक्ताय सदाभाषाय ते नमः नमो नमस्ते खिलकारणाय निष्कारणाय भूतकारणाय सर्वागमान्माय महार्णवाय नमोपवर्गाय परायणाय गुणारिच्छन्न च दुष्णपाय तच्छोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्न पशुपाशविमोक्षणाय मुक्ताय भूरिकरुणाय नमोलयाय स्वांशेन सर्वतनुभृन्न मनसि प्रतीत प्रत्यग्दृशे भगवते बृहते नमस्ते आत्मात्मजाप्तगृहवित्तजनेषु शक्तेर्दुष्प्रापणाय गुणसङ्गविवर्जिताय मुक्तात्मभिस्वहृदये परिभाविताय ज्ञानात्मने भगवते नम ईश्वराय यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टागतिमाप्नुवन्ते किं त्वाशिशोरात्यपि देहमव्ययम् करोतु मे दभ्रदयो विमोक्षणम् एकान्तिनोतश्च न कञ्चनार्थ वाञ्छन्ति ये वै भगवत्प्रपन्नः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त आनन्दसमुद्रमग्नः तमच्छरं ब्रह्म परं परेश मव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूर मनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचरः नामरूपविभेदेन हल्व्या च कलया कृतः यथार्चिशोग्रे सवितुर्गभस्तयो निर्यान्ति संयात्सकृत्सरोषिषः तथा यतो यं गुणसंप्रभावो बुद्धिर्मनः खानि शरीरसर्गः स वै न देवासुरमर्त्यतिर्यं न स्त्री न षण्डो न पुमान जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयता स देशः जिजीविषे नाहमिहामुयाके मन्तर्बहिश्चावृतये भयोन्याः इच्छामि कालेन यस्य विप्लव तस्यात्मलोकावरणस्य मोक्षम् सोऽहं विश्वं सृजं विश्वं विश्वं विश्ववेदसं विश्वात्मा मनजं ब्रह्म प्रणतोऽस्मि परं पदम् योगरन्धितकर्माणो हृदि योगविभाविते योगिनोऽयं प्रपश्यन्ति योगेशं तं नमोऽस्म्यहम् नमो नमस्तुभ्यमसह्यवेग शक्तित्रयाय अखिलधिगुणाय
प्रपन्नपालाय दुरंतशक्तये कदित्रियाणाम् अनवाप्नवर्तने नायं वेदसमात्मानं यक्षत्याहं धियाहतं तंदुरत्यय महात्म्यं भगवन्तमितोऽस्म्यहम्। हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे।